श्री गणपति स्तोत्र संस्कृत। श्री गणेशाय नमः। नारद उवाच। प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुष्कामार्थसिद्धये। प्रथम वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लंबोदरं पंचम च षष्ठं विकटमेव च सप्तम विघ्नराजेन्द्रं धूम्रवर्ण तथा षष्ठं नवम भालचंद्रं च दशम तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसन्ध्येय पठेन्नर न च विघ्नभयं तस्य सर्वसिद्धिकर प्रभो। विद्यार्थी लभते विद्या धनार्थी लभते धन पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् जपेत् गणपति स्तोत्रम् षड्भि मासे फलं लभेत् संवत्सरेण सिद्धि च लभते नात्र संशया। अष्टभ्यो ब्राह्मणेभ्यः च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। इति श्री नारद पुराणे संकटनाशं श्री गणेश स्तोत्र संपूर्णम्। इति शुभं भवति।